व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अमलानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीश। कृष्णाय वासुदेवाय हरये परमात्मने तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य पूर्वं काशिकादृष्ट्या अनन्तरं महाभाष्यदृष्ट्या विचारः भविष्यति। आदेच उपदेशे शिति यत् सूत्रं वर्तते एतत् सूत्रम् आत्मं विदधाति। अत्र धातोः इत्यस्य अत्र अनुवृत्तिर्भवति। तत्र धातोः इत्यस्य अनुवृत्तिः कस्मात् सूत्रात् भवति इति विचारणायाम् उच्यते यत् अत्र न तुष्यति। फलतः ग्लैत्री इत्यवस्थायाम् आदेच उपदेशे शिति इति सूत्रेण आत्वे सति ग्लात्री इति भवति, तस्य ग्लाता इति रूपं जायते। एवमेव तुमन् प्रत्यये ग्लातुम् इति तव्यत् प्रत्यये ग्लातव्यम् इति भवति। तथैव शो तनुकरणे इति धातोः त्रिच् प्रत्यये निशाता इति, तुमुन् प्रत्यये निशातुम् इति, तव्यत् प्रत्यये निशातव्यम् इति रूपं भवति। प्रश्नः भवति अत्र एच् किमर्थम् अत्र उक्तं वर्तते, एच् इति किम्? तदा उच्यते यदा एच् इति न स्यात् तर्हि अच इत्यस्य अनुवृत्तिः स्यात्। तेन अत्र आ इ उ रि लृ एतेषां स्थानेऽपि आत्वं स्यात्। यथा क्री धातु ह्री धातु अत्र त्रिच् प्रत्यये कृते सति यदा आत्वं स्यात् तर्हि अत्र कार्ता हार्ता इति रूपं भवेत्, न तु कर्ता हर्ता इति। अतः अत्र एच् इत्युच्यते तेन आत्वं न भवति, तेन गुणे सति कर्ता हर्ता इति रूपं भवति। उपदेशे इति किम्? चेता स्तोता। अत्र चेता इत्यत्र यः एकारः, स्तोता इत्यत्र यः ओकारः, सः औपदेशिकः नास्ति। अतुविधि ची धातोः स्तु धातोः त्रिच् प्रत्यये सार्वधातुकारधातु में गुणे कृते सति अत्र चेत चेत्री स्तोत्री इति रूपं भवति। अतः अत्र आत्मो न प्रवर्तते। अशीति इति किं? ग्लायति म्लायति इति ग्लै धातु म्लै धातु अत्र लटिति पिशपि सति अत्र ग्लै आति म्लै आति इत्यत्र यद्यपि एच् वर्तते, औपदेशिकः एच् वर्तते, तथापि अत्र षित् प्रत्ययः शप् परे भवति। अतः अत्र न प्रवर्तते एतत् सूत्रम् आत्मं विधातुम्। एवं रूपेण
एतस्य व्याख्यानं वर्तते। तथैव अग्रेपि प्रश्नः भवति कथं जगले मगले इति उच्यते। निदादौ प्रत्यये परे आत्वं न प्रवर्धति इति अर्थः तस्य भवति। एष इति शकारान्तः भवति, न तु शादिः शिदातिः, अतः तत्र भवति। अशितीति प्रसज्य प्रतिषेधः, न तु अत्र अयं पर्युदासः। तेन एतत् आत्वम् अनैमित्तिकं प्रागेव प्रत्योत्पत्तिर्भवति इति बोध्यम्। सुगलः सुम्लः अत्र आतश्चोपसर्गे इति कौ प्रत्ययः। सुग्लानः सुम्लानः अत्र आतो इत्यनेन अत्र इत्येवम् आदिसिद्धं भवति इति। आकाराधिकाराः त्वयं नित्यं स्मयते इति यावत् एवं रूपेण एतत् सूत्रस्य व्याख्यानं काशिकाकारेण विहितम्। अधुना भाष्यदृष्ट्या वयं विचारयामः। आदेच उपदेशे स्थिति इत्यत्र भाष्यकारः प्रथमेव प्रश्नम् उपस्थापयति। कथम् इदं विज्ञायते एज्य उपदेश इति आहोस्वित एजन्तं यदुपदेशः इति। अत्र कीदृशं व्याख्यानं करणीयम्? एज् यः उपदेशे एच् एवं व्याख्यानं करणीयम्, अथवा एजन्तं यत् उपदेशे एवं व्याख्यानं करणीयम्। अर्थात यह धातुः एजन्तः उपदेशे वर्तते तस्यात्वं भवति, अथवा उपदेशे यः एच् तस्य स्थाने आत्वं भवति। किम एतस्य अर्थः करणीयः? एतद् विषये अभिप्रायं वक्ति अत्र कैयटः। सः कथयति यदा उपदेश शब्देन करणसाधनेन शास्त्रम् उच्यते, उपदिश्यते अनेनिति उपदेशः, तदा विशेष्यस्य अनुपादानादेव नास्ति तदन्त विधिरित्ययं पक्षः भवति। एज्यः उपदेशे वर्तते। यदा तु कर्मसाधना उपदिश्यते असौ उपदेशः, तदा उपदेश शब्दः उपदिश्यमानार्थवाची षष्ठ्यर्थे च सप्तमी, तदा उपदेशस्य एचः विशेषणत्वात् अत्र तदन्त विधि भवति। अतः अजन्तः यः शब्दः तस्य सिद्धिभिन्ने सिदादि भिन्ने प्रत्यये परे अत्र आत्वं भवति। एजन्तं यद् उपदेशे समुदायश्च ग्लै प्रभृतिः प्राधान्येन उपदिश्यते धातुसंज्ञाध्यर्थः नान्तरीयकत्वेन तु अत्र अवयवः। एवं रूपेण एतस्य व्याख्यानं कैयटः करोति। प्रश्नः भवति किञ्चातः भवतु नाम अत्र कर्मसाधनो वा भवतु उपदेश शब्दः, करणसाधनो भवति, किम अनेन आयातम्? तदा उच्यते यदि विज्ञायते यः उपदेशः ढौकिता त्रौकिता अत्रापि प्राप्नोति। अत्र ढौक्रीति धातुः, तौक्रीति धातुः। अत्र उपदेशे या एचिति रीत्या अत्र ढौक्रिघटकः औकारः, तौक्रिघटकः औकारः अत्रापि गृहीतः स्यात्, अत्रापि दोषः स्यात्। अथ विज्ञायते एजन्तं यदि उपदेशः, अत्र दोषः न भवति। अत्र तु ढौक्रि तौक्रि इत्यत्र किमस्ति? एजन्तः धातुः सह नास्ति, अतः तत्र आत्मस्य प्रसक्तिरेव न स्यात्। किन्तु एजन्तं यदुपदेशः यदा इत्थं विज्ञायते तदा अत्रापि प्राप्नोति। एतदपि हि विदेशोद्भाने एजन्तः भवति उपदेशे। अर्थात विविदेशोद्भावेन इति ढौक्रि तौक्रित्यत्र ढौक् त्रौक इति तत्र भवति। तर्हि यहाँ पर तत्र एतस्मिन् स्थले एच एकः एव वर्तते। व्यविदेशोद्भावेन सोऽपि तत्र एजन्तत्वं तत्र विज्ञायेत, तेन अत्रापि यत्त्वं स्यात् इति भाष्यकारस्य कथनं वर्तते। ननु एजन्तं यदुपदेशे इत्यपि विज्ञायमाने अत्रापि प्राप्नोति। एतदपि हि व्यविदेशोद्भावेन एजन्तं भवति उपदेशे।
तदा उच्यते अर्थवता विविदेशोद्भावः। विदेशोद्भावोऽपि अर्थवता अर्थवान यः भवति तत्र वर्तते। ढौकि तौक् इत्यर्थः वर्तते इति कृत्वा तत्र विदेशोद्भावः न भवितुमर्हेत्। अर्थवता विदेशोद्भावः इति कथनस्य आशयः। अग्रे तावत् उच्यते ननु च एज यः उपदेशे इत्यभिज्ञायमाने दोषः न भवति। कथमिति अशितीत्युच्यते न च अत्र अशितं पश्यामः। अर्थात् अत्र शिदादि प्रत्ययः यदा प्रसज्य प्रतिषेधः स्यात् शित भिन्नः शित सदृशः प्रत्ययः गृहीतः स्यात्। अत्र न तु शित इत्युक्तं वर्तते। अर्थात् अत्र प्रसज्य प्रतिषेधः वर्तते न तु पर्युदासः। तो अत्र पर्युदासः नास्ति, प्रसज्य प्रतिषेधः वर्तते। प्रसज्य प्रतिषेधसत्वात् न तु शिति इत्युक्ते ढौकृ इत्यत्र ककारोऽपि अशित भवति। यदा वयं पर्युदासं स्वीकुर्मः तदा दोषः न भवति अयम् इति कथनस्य आशयः। किं कारणं नैव युक्तमनसदृशाधिकरणे तथा ह्यर्थगतिः न युक्तम् इव उक्तं च अन्यस्मिंस्तत्सदृशे कार्यं विज्ञायते तथा ह्यर्थो गम्यते इति कथनस्य आशयः। अर्थात् यदा घट इव वर्तते घटसदृशः तत्र गृह्यते। अघटम् आने इत्युक्ते घट भिन्नं किमपि अन्यद् द्रव्यम् आने घट सदृशं यद् भवेत्। एवं घट इव आने घटम इव आने इत्यत्रापि घट सदृशं कमपि अन्यं पदार्थम आने इति तस्य अर्थः भवति तत्सदृशत्वम्। यतोहि इयं परिभाषा वर्तते इवेन युक्तः यः शब्दः नया युक्तः यः शब्दः सः स्वभिन्नस्य स्वसदृशस्य संग्राहकः भवति तदा तदैव तस्य अर्थः गम्यते इति कथनस्य आशयः भवति। तद् यथा लोके अब्राह्मणम् आनय इत्युक्ते ब्राह्मण सदृशम् आनयति न तु ब्राह्मण भिन्नं कमपि आनयितुम् अर्हति। नासौ लोष्टम् आनीय कृति भवति। लोष्टम् आनीय अपि स्यात्। लोष्टः अयं यः वर्तते स तु ब्राह्मणः नास्ति इत्युक्ते स न भवति। अपि तु ब्राह्मणम् अब्राह्मणम् आनय इत्युक्ते ब्राह्मण भिन्नं ब्राह्मण सदृशं क्षत्रियं प्रत्यये परे तेन दोषः न भवति। कथमिति यतोहि शीतभिन्नं किं स्यात्। शीतभिन्नं शीतसदृशः शीतभिन्नः शीतसदृशः प्रत्ययः भवति। किं चान्यत् अशित शीतसदृशं प्रत्ययः। इदं तर्हि गलै ग्लानीयं म्लै म्लानीयं वेय वानीयं शो निशानीयं परत्वात् अत्र आयादयः प्राप्नुवन्ति। इदम् एवं तत्र उच्यते परत्वात् अत्र आयादयः स्युः। एतद्विषयेपि कैयटः कथयति तत्र एतदपीति प्रतीकमादाय। यदा अत्र पूर्वं भाष्यग्रन्थे कथितं वर्तते यत् एतदपि हि विदेशोद्भावेन एजन्तं भवति उपदेशे। तस्मिन् विषये कैयटः कथयति उपदेशोऽपि अयम् औकारः भवति नान्तरीयकत्वात् अवयवानाम् उपदेशित्वात् इत्युक्तत्वात्। अर्थात् नान्तरीयकत्वात् अवयवानामपि उपदेशः भवति इति कृत्वा औ अपि औपदेशिकः भवति इत्यर्थः। अग्रे यदुक्तम् अर्थवताभ्यविदेशद्भावः करणीयः तदा उच्यते यः शब्दः अर्थवान् तस्यार्थोपादान परित्यागाभ्यां विदेशोद्भावः भवति। कथं बुद्ध्या नानत्वकल्पनात् यथा इयाय इतीण इत्यादौ राहुः
इति शिरो मात्रस्य समुदायस्य अर्थक्रियाकरणात् भेद विवक्षया तथा व्यवहारः भवति। एवं अनर्थ के छिन्ने देवदत्त शिरसि सुशील स्थूल शिरा अयम देवदत्ता इति तत्र कथम न प्रवर्तते असहायत्वात्। असहाय व्यभिदेशभावा न तो ससहाय इति कथितं वर्तते। तो यत्र ससहायत्वं वर्तते तत्र व्यभिदेशभावः न भवति इति एवं रूपेण तत्र प्रतिपादितम्। अतः अद्यन्तवदेकस्मिन् इत्यति देशोऽपि न प्रवर्तते दोषस्य उद्भावनमत्र। अर्थात अत्र पर्युदास पक्षे समानाश्रयत्वात् अस्य आयादीनां च अनित्यत्वाच्च तेषाम् अत्र विप्रतिषेधोपत्तेः सत्त्वात् तत्परत्वात् इति कथनं साधु भवति। एवं रूपेण कैयटः एतस्य व्याख्यानं विदधाति। अग्रे तावत् विचारं कुर्वन् भाष्यकारः कथयति ननु च एजन्तं यत् उपदेशे इत्यभिज्ञायमाने परत्वात् आयादयः प्राप्नुवन्ति। अर्थात द्वितीय पक्षेपि कर्म पक्षे प्राप्नुवन्ति आयादयः। तेन किं करणीयम् उच्यते सन्तु नाम आयादिषु कृतेषु स्थान भावेन एज ग्रहणेन ग्रहणात् पुनः आत्मं भविष्यति। अर्थात आयादिषु कृतेष्वपि तत्र स्थान भावः क्रियते। स्थान भावः तत्र एच्त्वम् आदाय तत्र आत्मं कर्तुं शक्यते इति प्रतिपादयति। तदा उच्यते ननु च एज यः उपदेशे इति इत्यभिज्ञायमाने परत्वात् आयादिषु कृतेषु स्थानवद्भावात् एज ग्रहणेन ग्रहणात् तत्रापि आत्मं भविष्यति। तर्हि कथं भवान् अत्र एवं ब्रवीति उच्यते न भविष्यति। कथम् अनल विधौ स्थानिवद्भावः अर्थात अनल विधौ तत्र स्थानिवद्भावः भवति अल विधौ न भवति। अयं विधिः अल विधिः वर्तते अतत्र निषेधः प्रवर्तेत। एज यः उपदेशे इति व्यवस्थायां यदा एजन्तमित्युच्यते तदा नास्ति दोषः। कथं तत्र अल विधिर्नास्ति तत्र अनल विधिः वर्तते तस्मात् हेतु तत्र दोषः न भवति। एवं तर्हि यजन्तं यत् उपदेशे इत्यभिज्ञायमाने अत्र हूतः हूतवान् अत्रापि प्राप्नोति। ये तो अत्र ह्वेय धातु इति वर्तते। ह्वेय धातु तत्प्रत्यये कृते सति संप्रसारणे हुत इति भवति। एवं ह्वेय धातु तवतु प्रत्यये संप्रसारणाधिकारे सति हुतवान् इति रूपं भवति। अत्रापि स्थानिवद्भावात् अत्र एत्वम् आदाय अत्रापि आत्वं स्यात्। तेन हातः हातवानि रूपं स्यात्। हुतः हूतवान् हूतः हूतवान् इति रूपं न स्यात्। उच्यते भवति भवत्येव अत्र आत्वम्। अत्र आत्वं तु भवति। तर्हि यदा आत्वं भवति तर्हि श्रवणं कथं न भवति आत्वस्य? श्रवणं कस्मात् न भवति? उच्यते पूर्वत्वम् अस्य भवति। अर्थात् अत्र पूर्वरूपः भवति। तो पूर्वरूपस्य अत्र सत्त्वात् अत्र श्रवणं भवति। उच्यते न सिद्ध्यति। पूर्वत्वस्य भवति अतः न सिद्ध्यति। तर्हि अत्र प्रश्नः भवति किं करणीयम्? आत्वं वा करणीयं पूर्वरूपं वा करणीयम्? इदमिह संप्रधार्यम् आत्वं क्रियतां पूर्वत्वम् इति क्रियतां। किमत्र कर्तव्यम्? उच्यते परत्वात् पूर्वरूपत्वम्। तदा पूर्वरूपत्वं प्रथमं स्यात्। एवं तर्हि इदमाह संप्रधार्यम् आत्वं क्रियतां संप्रसारणमिति। पूर्वम् आत्वं क्रियताम् अनन्तरं संप्रसारणम्।
तर्हि किमत्र करणीयम् उच्यते परत्वात् आत्मं करणीयम् उच्यते संप्रसारण तो नित्यं कृतेपि आत्मे प्राप्नोति अकृतेपि कृताकृत प्रसंगी विधिर्नित्यः अतः अत्र संप्रसारणं नित्यं भवति तो नित्य परत्वात् संप्राप्तस्य आत्मस्य निषेधं विधाय नित्यत्वात् अत्र आत्मं स्यात् इति कथनस्य आशयः उच्यते आत्ममपि नित्यं वर्तते कृतेपि संप्रसारणे प्राप्नोति अकृतेपि प्राप्नोति तदा उच्यते एवं नास्ति आत्मं तु अनित्यमेव न हि कृते संप्रसारणे प्राप्नोति संप्रसारणे कृते आत्मस्य प्राप्तिरेव न स्यात् तदा उच्यते अंतरंगम पूर्वत्वेन बाध्यते यतो यत् अंतरंगम तत्पूर्वत्वं तेन बाध्यते अंतरंगेन शास्त्रेण तदा उच्यते यस्य च लक्षणान्तरेण निमित्तं विहन्यते न तत् अनित्यम् यस्य अन्येन लक्षणे निमित्तं विहन्यते तद् अनित्यं न भवति तदा उच्यते न च संप्रसारणम् एव आत्मस्य निमित्तं विहन्ति संप्रसारणम् आत्मस्यैव निमित्तं विहन्ति अवश्यं लक्षणान्तरं पूर्वत्वं प्रतीक्षताम् तेन उभयोः नित्ययोः परत्वात् आत्मे कृते पुनः संप्रसारणम् अनन्तरं संप्रसारण पूर्वरूपत्वं तर्हि कुत्रापि दोषः न भवति इति प्रतिपादितवान् भाष्यकारः कार्यकृतत्वात् पुनरात्मं न भविष्यति कार्यकृते पुनः आत्मस्य प्राप्तिर्न स्यात् अग्रे तत्र भाष्यकारः प्रतिपादयति अथापि कथंचित् आत्मम् अनित्यं स्यात् भवतु नाम कथंचित् यदा आत्मम् अनित्यं भवति तो एवमपि न दोषः भवति कथम् उपदेशग्रहणं न करिष्यते अत्र उपदेशग्रहणस्य आवश्यकता एव नास्ति तर्हि कथम् अत्र विचारः स्यात् तस्मिन् विषये उच्यते अत्र उपदेशग्रहणं न करिष्यते तेन अत्र दोषः न भवति अग्रे तावत् तस्मिन् विषये एव कथयति यदि तन्न क्रियते चेतास्तोता इत्यत्र प्राप्नोति यदा उपदेशग्रहणं न क्रियते तर्हि ची धातोः स्तुञ् धातोः अत्र त्रिच् प्रत्यये गुणे चेता स्तोता इत्यत्रापि एकारः वर्तते धातु संबन्धी वर्तते एजन्तः वर्तते तत्रापि आत्मं स्यात् उपदेशग्रहणं यदा क्रियते तदा अत्र दोषः न भवति इति कश्चन ब्रूते चेत् तदा भाष्यकारः प्रतिपादयति अत्र दोषः नास्ति नैष दोषः आचार प्रवृत्तिर्ज्ञापयति न हि परनिमित्तकस्य आत्मं भवति परनिमित्तकस्य आत्मं न भवति यदयं क्रीं जीनामृणौ इति सूत्रेण आत्मं शास्ति न तत्रापि क्रेता जेता इत्यत्र आत्मं स्यात् क्रीं जीनाम् इति सूत्रस्य आत्मविधायकस्य आवश्यकता एव न स्यात् भाष्यकारः कृतवान् तत्र सूत्रकारः तादृशं स्वरूपं तस्य स्वीकृतवान् अनेन ज्ञायते यत् अत्र दोषः न भवति तदा उच्यते अत्र एतद् ज्ञापकं न भवितुमर्हति कथं नियमार्थं तद् भविष्यति नियमार्थम् एतस्यात् मीनोति दीगां ल्यपि च इत्यत्र एज् ग्रहणम् अनुवर्तयति तदा उच्यते एवं तर्हि ग्लै ग्लानीयं म्लै म्लानीयं शो निशानीयं परत्वादत्र आयादयः प्राप्नुवन्ति तदा उच्यते आचार्य प्रवृत्तिर्ज्ञापयति अर्थात शिति अपि तेषां बाधा स्यात् एतस्मिन् विषये अत्र अथवेत्यादिना पुनः अग्रे विचारयन् भाष्यकारः कथयति अथवा पुनरस्तु एज यः उपदेशः अर्थात् करण साधना एव उद्देश्यं तत्र भवति तदा उच्यते ननु चोक्तं ग्लै ग्लानीयं म्लै म्लानीयं वेयवानीयं शो निशानीयं परत्वात् आदयः आयादयः प्राप्नुवन्ति एतत् कथनं भवतः वर्तते तदा उच्यते अत्रापि शित् प्रतिषेधः ज्ञापकः
या अशित इति प्रतिषेधः वर्तते, सः ज्ञापकः वर्तते। परत्वात् आयादयः प्राप्नुवन्ति, परत्वात् आयादः प्राप्नुवन्ति। अत्रापि षित् प्रतिषेधः ज्ञापकः, न आयादयः आत्मं बाधन्ते, आयादः आत्मं नैव बाधन्ते इत्यर्थः। तेन आत्वे एषु उपसंख्यानम्, आत्वे एषु उपसंख्यानं कर्तव्यं। जगले मगले अशितीति प्रतिषेधं वक्तव्यम्। एवं तथा कर्तुं शक्यते। तदा उच्यते अत्रापि दोषः न, तदां नैष दोषः। नैवं विज्ञाते शकार एव यस्य सोऽयं षित् न षित् इति अशित् इति एव नैव विज्ञाते। किं तर्हि शकारः इति षित् न षित् इति अशित्, अशित् इति अर्थात् षित् भिन्ने प्रत्यये परे इति कृत्वा तस्य अर्थः जायते। तदा उच्यते यद्देवं स्तनन्धयः इत्यत्रापि प्राप्नोति, स्तनन्धयः इत्यत्रापि प्राप्नुयात्। अत्रापि शप् षित् भवति इति प्रतिपादित बात। तदा एवं अथवेत्यादीना अग्रे तावत् कथयति भाष्यकारः। अथवा पुनः अस्तु एज्यः उपदेशः ननु चोक्तं ग्लै ग्लानीयं म्लै मलनीयं वेयवानीयं शो निशानीयं परत्वात् आयादः प्राप्नुवन्ति। अत्रापि षित् प्रतिषेधः ज्ञापकः, नायदः आत्मं बाधन्ते। आत्वे एष उपसंख्यानम्, आत्मविषये एष इत्यस्य उपसंख्यानं करणीयं। जगले मगले अशितीति प्रतिषेधः प्राप्नोति उच्यते। नैष दोषः नैवं विज्ञाते शकार एव इति यः सोऽयं षित् न षित् इति अशित्। किं तर्हि शकारः इति षित् न षित् इति अशित्, अशित् इति एवं रूपेण अर्थात् कर्मधारय समासः अत्र न तु बहुव्रीहि समासः इति कथनस्य आशयः। यद्देवं स्तनन्धयः अत्रापि प्राप्नोति, यतोहि अत्रापि शप् षित् भवति। एतद्विषये अत्र कैयटः अत्रापि शप् षित् भवति इत्यस्य विषये कथयति। आत्मनिवृत्तिरेव शपः प्रयोजनं। शपः प्रयोजनं किं वर्तते? आत्मं न भवेति। अत्र षित् इति पद विषये भाष्यकारः कथयति किं पुनरयं पर्युदासः यद अन्यत् षितः इति आहोसित प्रसज्यायं प्रतिषेधः षिति न इति। अर्थात अशीत इत्यत्र किं करणीयं? प्रसज्य प्रसेदः स्वीकरणीयः, अर्थात न प्रसज्य प्रसेदार्थे वर्तते अथवा पर्युदासेर्थे वर्तते। तर्हि यदा पर्युदासे अर्थ वर्तते षित् भिन्ने षित् सदृशे प्रत्यये परे इति अर्थः स्यात्। यदा अन्यश्चितः इति अर्थः। यदा प्रसज्य प्रतिषेधः आहुषित प्रसज्य प्रतिषेधः तदा षितिन, षितिन अर्थात षित् प्रत्यये परे आत्मं न भवति इत्यर्थः। पश्चात्र विशेषात्र विशेषः कः वर्तते? अत्र एतद् विषये भाष्यकारः कथयति अशित् अशिति इति एकादेशे प्रतिषेधः आदिवत्वात्। अशिति एकादेशे प्रतिषेधः वक्तव्यः ग्लायन्ति म्लायन्ति इत्यत्र। किं कारणम्? आदिवत्वात्। तत्र आदिवत्वं भवति। षिदशितोः एकादेशः अशितः आदिवत् स्यात्, अशितः आदिवत् भवति। अस्ति अन्यत् षिति इति कृत्वा आत्मं प्राप्नोति। अर्थात् अत्र षितात् अन्यः, षितः अन्यः इति कृत्वा अत्र आत्मं भवितुमर्हति। तो एवं रूपेण एतस्य व्याख्यानं वर्तते। अग्रेपि तत्र एतस्य सूत्रस्य ग्रन्थः भाष्यग्रन्थः वर्तते, किन्तु अद्य सम्यक्तया नेटवर्क नास्ति इति कृत्वा अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।